कच्चित् इति प्रश्नार्थकम् एकम् अव्ययमस्ति। कुशली अस्ति किम् इति पृच्छति, तद्वदेव कुशली अस्ति कच्चित्, कच्चित् इति प्रश्नार्थकम् एकम् अव्ययम्। वदामि, वाल्मीकिरामायणे एकः सर्गः अस्ति। यदा भरतः अरण्यम् आगच्छति, रामः अरण्ये भवति, भरतः तं द्रष्टुम् अरण्यम् आगच्छति, तदा रामः प्रश्नान् पृच्छति, प्रश्नपरम्परां पृच्छति। तत्र एवमस्ति वा, तत् कुशलं वा, सर्वमस्ति। तस्य सर्गस्य नाम एव कच्चित् सर्गः। प्रतिश्लोकं कच्चित् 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 किं किं किम् इति प्रश्नः भवति। कुशली अस्ति किम्, एतत् जातं किं, तद् जातं किं, प्रजाः कुशलिनः सन्ति किं, सर्वत्रापि कच्चित् कच्चित् इति भवति, कच्चित् सर्गः। अतः किम् इत्यार्थकम् अव्ययम्। किञ्च इति अपि एकम् अव्ययम्। अपि च इत्यर्थेपि किञ्च इत्यस्य प्रयोगः अस्ति। प्रसङ्गवशात् वक्तव्यं किञ्च इत्यस्य अर्थः। आम् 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 आम्, तत्रापि कच्चित् अस्ति भगवद्गीतायां, भगवद्गीतायाम् अस्ति। भगवद्गीता मया उक्तं श्रीमद्रामायणे, वाल्मीकिरामायणे अरण्यकाण्डे एकः सर्गः अस्ति, कच्चित् सर्गः इत्येव तस्य नाम। अस्तु। बहुना, तत्र तु किं बहुना उक्तेन इति न उच्यते, किं बहुना, बहु इति शब्दः तत्र, किं बहुना इति यत्र भवति, किं बहुना उक्तेन, नाम बहु उक्तं चेदपि किं प्रयोजनं, बहुना उक्तेन, तत्र शब्दः बहुः बहु बहवः इत्यस्ति किल, बहुना उक्तेन किम् इति तत्र उक्तेन इति शब्दः तत्र नास्ति, अध्याहारः करणीयः, किं बहुना उक्तेन इति तात्पर्यम्। अधिकेन उक्तेनापि किं प्रयोजनम्, अतः न वदामि, किं बहुना। अन्यः प्रश्नः अस्ति वा? अस्तु। समाप्तिः कदा इति प्रश्नः अस्ति, 1 भोजनसमये। इदानीं कियत्पर्यन्तम् अभवत्? ओहो, मुख्यं कालिदासस्य आगमनं भवेत्। इदानीं सा कथा मध्ये किञ्चित् स्थगिता इव अस्ति न वा? शङ्करकविः आगतवान्, श्लोकम् उक्तवान्, महाराजः सन्तुष्टः अभवत्। किं दत्तवान् तस्मै? 12 लक्षं दत्तवान् अस्ति। पण्डितानां मध्ये किञ्चित् असूया उत्पन्ना अभवत्। राजा तु इदानीं कुत्र गतवान् अस्ति? गृहं गतवान् अस्ति। तदा एते परस्परं चर्चां कृतवन्तः, वयम् अत्रैव भवामः, अस्माकं तु कियत् धनं ददाति? केवलं 1 लक्षं ददाति, किन्तु तस्मै 12 लक्षं दत्तवान्। किमेतत्? सः कः? ग्राम्यः सः शङ्करः, किमस्य प्रागल्भ्यम् इति उक्तवन्तः। तदनन्तराध्याये कालिदासस्य आगमनं भवति। अस्य तस्य च सम्बन्धः अस्ति, कालिदासस्य आगमनम्। इत्येवं कोलाहलरवे जाते कश्चित् अभ्यगात् कनकमणिकुण्डलशाली दिव्यांशुकप्रावरणः नृपकुमारः इव मृगमदपङ्ककलङ्कितगात्रः नवकुसुमसमर्भ्यर्चितशिराः चन्दनाङ्गरागेण विलोभयन् विलासः इव मूर्तिमान् कविता इव तनुमाश्रितः शृङ्गाररसस्य स्यन्दः इव सस्यन्दः महेन्द्रः इव महीवलयं प्राप्तः विद्वान्। कालिदासः आगतः सः। इत्येवं कोलाहलरवे जाते सति, कोलाहलस्य रवः शब्दः, कोलाहलरवः यदा जातः तदा कश्चित् अभ्यगात्, आगतवान्, कश्चन अभ्यगात् कश्चन। सः कथमस्ति इति चेत् कनकमणिकुण्डलशाली। कीदृशं कर्णकुण्डलं धृतवान् अस्ति इति चेत् कनकमणि, सुवर्णमणि निर्मितं कुण्डलं धृतवान् अस्ति। कनकमणिकुण्डलशाली दिव्यांशुकप्रावरणः, प्रावरणं प्रावारकरूपेण
एतादृशं वस्त्रं कीदृशं धृतवान् अस्ति वस्त्रमिति भवति प्रावाहरकं यदस्ति तत् कीदृशमस्ति इति चेत् दिव्यांशुकम् अंशुकं वस्त्रं दिव्यवस्त्रेण निर्मितं प्रावरणं तस्य अस्ति तादृशम् उत्तरीयं वस्त्रं वा युतकं वा करांशकं वा किमपि वस्त्रं धृतवान् अस्ति सः दिव्यांशुकप्रावरणः नृपकुमारः इव कः इव अस्ति राजकुमारः इव अस्ति नृपकुमारः इव मृगमदपङ्ककलङ्कितगात्रः तस्य शरीरे सर्वत्र मृगमदपङ्कं लेपितवान् अस्ति मृगमदः तत्र किं वक्तव्यं कश्चन मृगः भवति तस्य मृगस्य किं शरीरस्य भागं स्वीकृत्य सुगन्धद्रव्यम् इति वदन्ति तस्य निर्माणं कुर्वन्ति कस्तूरीमृगः तथा मृगमदः मृगमदेन तस्य गात्रं सर्वमपि कलङ्कितमस्ति कलङ्कितं नाम अंकितम् इत्यर्थः शरीरे सर्वत्र मृगमदेन अलङ्कारं कृतवान् अस्ति तादृशः मृगमदस्य पङ्कः नाम किञ्चित् तद् जलमयं कृत्वा तेन सह लेपनं कृतवान् अस्ति अतः मृगमदपङ्ककलङ्कितगात्रः सः अनन्तरं नवकुसुमसमभ्यर्चितशिराः शिरसि सः कुसुमानि अपि धृतवान् अस्ति पुरातनकाले पुरुषाः अपि पुष्पाणि धरन्ति स्म पुरातनकाव्येषु लभ्यते अतः सः नवकुसुमैः समभ्यर्चितमस्ति अलङ्कृतमस्ति तस्य शिरः यस्य शिरः एवम् अलङ्कृतं भवति सः कुसुमसमभ्यर्चितशिराः इति भवति समस्तं पदमस्ति कुसुमसमभ्यर्चितशिराः अस्ति कानि कुसुमानि तत्रापि नवकुसुमानि ह्यः आनीतानि पुष्पाणि न अद्यैव आनीतानि प्रत्यग्राणि पुष्पाणि सन्ति अतः नवकुसुमसमभ्यर्चितशिराः समभ्यर्चितं नाम अलङ्कृतम् इति तात्पर्यम् अलङ्कृतशिराः चन्दनाङ्गरागेण विलोभयन् चन्दन अङ्गरागमस्ति अङ्गरागं शरीरलेपनद्रव्यम् अङ्गरागम् इत्यादिकं तादृशमेव अङ्गवर्णः तादृशम् अङ्गरागेण विलोभयति लोकमेव विलोभयन्निव अस्ति सः इत्युक्ते अन्येषु सर्वेषु अपि कुतूहलं जनयति आसक्तिं जनयति विलोभयन् सः विलासः इव मूर्तिमान् विलासः इति यद्वदन्ति तद्विलासः एव यदि मूर्तिमान् भवति चेत् किं करोति सर्वानपि विलोभयति अतः मूर्तिमान् विलासः इव अनन्तरं कविता इव तनुमाश्रितः तनुम् आश्रितः कविता इव एका कविता एव यदि शरीरम् आश्रित्य आगच्छति रूपं धृत्वा आगच्छति चेत् कथं भवति तथा अस्ति कालिदासः खलु अतः कविता इव तनुम् आश्रितः शृङ्गाररसस्य स्यन्दः इव शृङ्गाररसः एव स्यन्दते नदी स्यन्दते निर्गच्छति जलं तथा शृङ्गाररसः एव स्यन्दते इव प्रवाहः इव सस्य प्रवाहः इव सस्यन्दः महेन्द्रः इव महेन्द्रपर्वतः अस्ति सः महेन्द्रपर्वतः सस्यन्दः स्यन्दसहितः अस्ति चेत् तथा अस्ति एषः सस्यन्दः महेन्द्रः महेन्द्रपर्वतः इव अनन्तरं महीवलयं प्राप्तः विद्वान् सः अनन्तरं महेन्द्रः नाम महेन्द्रपर्वतः नाम इन्द्रः एव देवेन्द्रः एव महेन्द्रः महीवलयं प्राप्तः महेन्द्रः इव देवेन्द्रः एव भूमण्डलम् आगतवान् इव महीवलयं प्राप्तः महेन्द्रः इव विद्यमानः एषः कश्चन विद्वान् आगतवान् अनन्तरं तं स्यन्दसहितः सस्यन्दः स्यन्दसहितः सस्यन्दः स्यन्दः प्रवाहः जलं स्यन्दते इति वदामः किल जलस्य स्यन्दः अस्ति प्रवाहः अस्ति इत्यर्थः सस्यन्दः किन्तु लघुः चेत् प्रवाहः इति न उच्यते स्वल्पं जलम् आगच्छति भवति चेत् स्यन्दः इत्युच्यते स्यन्दसहितः तादृशः स्यन्दसहितः
शाली इति कुत्र अस्ति? कुण्डलशाली, कुण्डलेन शालते इति कुण्डलशाली, शोभते कुण्डलशाली, कुण्डलेन शोभमानः। अनन्तरं रथः नस्य स्यन्दनशब्दः अस्ति। मम संशयोत्पन्नः, सस्यन्दः स्यन्दनशब्दस्य रथशब्दः अस्ति। स्यन्दः इत्यस्य रथः इत्यस्ति वा अर्थः अस्ति वा द्रष्टव्यं, स्यात् द्रष्टव्यं, न जानामि। स्यन्दनं नाम रथः, केवलस्य स्यन्दशब्दस्य रथः अस्ति इति अर्थः अस्ति वा नास्ति वा न जानामि, द्रष्टव्यम्, अतः न उक्तवान्। इति चेत् सस्यन्दः महेन्द्रः चेत् रथसहितः इति अर्थः भवितुमर्हति, किन्तु केवलस्य स्यन्दशब्दस्य रथः इति अर्थः अस्ति वा नास्ति वा अहं न जानामि। स्यन्दनशब्दस्य अर्ति द्रष्टव्यं, दृष्ट्वा पुनः आवश्यकं चेत् कोशं दृष्ट्वा वक्तव्यं मया। कोशः अत्र नास्ति, अतः वक्तुं न शक्नुयाम्। पश्यामः। अनन्तरम् एवं कश्चन विद्वान् आगतवान्, सः एव कालिदासः। तं दृष्ट्वा महीवलयं भूवलयं भूमण्डलं, भूमण्डलम् आगतः देवेन्द्रः इव अस्ति सः। आगतः सुन्दरः विद्वान् अस्ति। तं दृष्ट्वा सा विद्वत्परिषत् भ्रमकौतुकयोः पात्रम् आसीत्। तं दृष्ट्वा सा विद्वत्परिषत्, विदुषां परिषत् मण्डलं, परिषत् शब्दः स्त्रीलिङ्गशब्दः, अतः सा विद्वत्परिषत् भ्रमकौतुकयोः पात्रम् आसीत्। भ्रमस्यापि पात्रम् आसीत्, तस्य भ्रमः उत्पन्नः। कः आगतः एषः इति भ्रमः उत्पन्नः। कौतुकमपि उत्पन्नं, कौतुकं कुतूहलम् आश्चर्यम्। अतः भ्रमस्य कौतुकस्य च पात्रम् आसीत्। पश्यन्तु, विद्वत्परिषत् पात्रम् आसीत्। पात्रम् इति नपुंसकलिङ्गे, किमर्थं? नित्यनपुंसकलिङ्गशब्दः अस्ति। सा विद्वत्परिषत् कौतुक अनन्तरं भ्रमकौतुकयोः पात्रम् आसीत्। सामान्यतः वयं किं वदामः? विद्वत्परिषत् स्त्रीलिङ्गशब्दः, पात्र आसीत् इति वदेम कदाचित्, न? पात्रम् आसीत्, भ्रमकौतुकयोः पात्रम् आसीत्। सत्यं, भाजनं पात्रं शब्दद्वयमपि तथा। पात्रम् अर्थः किं वक्तव्यं? न आस्पदम्, आश्चर्यस्य आस्पदमस्ति। गुरवः सन्ति, गुरवः सर्वेषाम् अस्माकम् आदरपात्रम्, आदरस्य पात्रम्, आदरस्य योग्यम् इत्यर्थः। आदरपात्रम् एवमेव आदरपात्रं, कौतुकपात्रं, विस्मयपात्रम् इति वदामः। अस्य स्थानं भाजनम् इत्यर्थः। तं दृष्ट्वा सा विद्वत्परिषत् भ्रमकौतुकयोः पात्रम् आसीत्। स च सर्वान् प्रणिपत्य प्राह। कालिदासः प्रथमवारम् आगच्छन्नस्ति, अतः सः सर्वानपि प्रणिपत्य नमस्कारं कृत्वा नमस्कृत्य प्राह। कुत्र भोजनृपः, भोजराजः कुत्र इति पृच्छन्नस्ति सः। ते तम् ऊचुः, ते सर्वे तम् उक्तवन्तः, इदानीमेव सौधान्तरं गतः। किञ्चित् पूर्वं गतवान् किल, इदानीमेव सौधान्तरम्, अन्यत् सौधं सौधान्तरं, स्वस्य गृहमस्ति, सौधमस्ति पार्श्वे एव, अतः सौधान्तरं गतः। ततः असौ प्रत्येकं तेभ्यः ताम्बूलं दत्त्वा, अनन्तरम् एषः कालिदासः किं कृतवान् इति चेत्, प्रत्येकं तेभ्यः, तेषु एकैकस्मै अपि प्रत्येकं जनाय, प्रत्येकं तेभ्यः प्रत्येकं ताम्बूलं दत्त्वा, गजेन्द्रकुलगतः मृगेन्द्रः इव आसीत्। सर्वेषां गौरवसमर्पणार्थम् एकैकस्मै अपि ताम्बूलं दत्तवान्। तदा ते सर्वेपि मुखपिदानं कृतवन्तः। गौरवं न ददाति चेत् कोलाहलं कुर्युः, किन्तु सः सर्वान् नमस्कृत्य एकैकस्मै अपि ताम्बूलं दत्तवान्। तदा ते सर्वेपि मुखपिदानं कृतवन्तः। अतः सः कीदृशः अभवत् इति चेत्, गजेन्द्रकुलगतः मृगेन्द्रः इव।
गजेन्द्रकुलं गजानां कुलम् अस्ति तत्र गतः कश्चन मृगेन्द्रः इव सिंहः इव अभवत्। सिंहं दृष्ट्वा सर्वेपि गजाः यदा तूष्णीं तिष्ठन्ते तथा ते सर्वेपि इदानीं मौनम् आश्रितवन्तः। तथा अभवत्। ततः सः महापुरुषः शङ्करकविप्रदानेन कुपितान् तान् बुद्ध्वा प्राह। तदा सः ज्ञातवान् एते सर्वेपि केनापि कारणेन कुपिताः सन्ति इति ज्ञातवान्। प्रायशः पृष्टवान् इति मन्ये, कृपया वदन्तु किमर्थं कुपिताः सन्ति इति। अतः ज्ञातवन्तः शङ्करकविः इति कश्चन आगतवान्, तस्मै अस्माकं महाराजः 12 लक्षं नाणकानि दत्तवान् इति उक्तवन्तः। अतः सः शङ्करकविप्रदानेन शङ्करकवये यत् प्रदानं कृतं तेन शङ्करकविप्रदानेन कुपितान् तान् बुद्ध्वा, बुद्ध्वा नाम ज्ञात्वा, तान् बुद्ध्वा सः प्राह। इदानीं सः ज्ञातवान्, अनन्तरं सः प्राह वदति, भवद्भिः शङ्करकवये 12 लक्षानि प्रदत्तानीति न मन्तव्यम्। महाराजः वस्तुतः शङ्करकवये 12 लक्षानि दत्तवान्, किन्तु भवद्भिः तथा न चिन्तनीयम्। भवद्भिः शङ्करकवये 12 लक्षानि प्रदत्तानीति न मन्तव्यं, न ज्ञातव्यं, न चिन्तनीयम्। अभिप्रायस्तु राज्ञः नैव बुद्धः। वस्तुतः महाराजस्य अभिप्रायः अन्यः एव अस्ति। सः अन्यः अभिप्रायः भवद्भिः न बुद्धः, न ज्ञातः, नैव बुद्धः। यतः शङ्करपूजने प्रारब्धे शङ्करकविस्तु एकेनैव लक्ष्येण पूजितः। वस्तुतः शङ्करकविं दृष्टवान् महाराजः, तदा सः शङ्करस्य स्तुतिं कर्तुं चिन्तितवान् सः। अतः शङ्करकविपूजने प्रारब्धे शङ्करकविः एकेन लक्ष्येण पूजितः। शङ्करस्य पूजां कर्तुं महाराजः आरब्धवान् आसीत्। ततः प्रथमम् 1 लक्षं रूप्यकं तु शङ्करकवये दत्तवान्, किन्तु तन्निष्ठान् तन्नाम्ना विभ्राजितान् 11 रुद्रान् शङ्करान् अप्रत्यक्षान् ज्ञात्वा तेषां प्रत्येकम् एकैकं लक्षं तस्मै शङ्करकवये इति शङ्करमूर्तये प्रदत्तम् इति राज्ञः अभिप्रायः। अतः 1 लक्षं साक्षात् शङ्करकवये, पुनः 11, तस्मिन् 11 रुद्राः सन्ति। 11 रुद्राः अत्यन्तं प्रसिद्धाः सन्ति। तन्निष्ठान्, तत्र स्थितान्, तन्निष्ठान् तन्नाम्ना विभ्राजितान्, ते सर्वेपि शङ्करशब्देन विराजिताः सन्ति। 11 रुद्राः इति कथ्यन्ते, सर्वेपि रुद्रनाम्ना कीर्तिताः। अतः एते सर्वेपि शङ्करनाम्ना कीर्तिताः सन्ति, तन्नाम्ना विभ्राजिताः सन्ति। तान् 11 रुद्रान् शङ्करान् अप्रत्यक्षान् ज्ञात्वा, ते वस्तुतः प्रत्यक्षाः न सन्ति किन्तु अप्रत्यक्षाः सन्ति इति ज्ञात्वा तेषां प्रत्येकम् एकैकं लक्षं तस्मै शङ्करकवये एव शङ्करमूर्तये, शङ्करकविः एव शङ्करमूर्तिः इति चिन्तयित्वा तस्मिन् 11 रुद्राः अपि सन्ति इति चिन्तयित्वा तदर्थं प्रदत्तम् इति राज्ञः अभिप्रायः। अतः शङ्करकवये तु 1 लक्षमेव दत्तं, पुनः 11 लक्षरूप्यकाणि केभ्यः दत्तानि इति चेत् 11 रुद्रेभ्यः दत्तानि। एषः महाराजस्य अभिप्रायः अस्ति, भवद्भिः सः अभिप्रायः न ज्ञातः। एषः राज्ञः अभिप्रायः इति सर्वेपि चमत्कृताः तेन। कालिदासस्य व्याख्यानं श्रुत्वा ते सर्वेपि चमत्कृताः अभवन्, चमत्कारं प्राप्तवन्तः। ततः कोऽपि राजपुरुषः तद्विद्वत्स्वरूपं राज्ञे निवेदयामास। तावति काले कश्चन राजपुरुषः, तत्र विद्यमानेषु एकः राजपुरुषः शीघ्रम् अन्तः गतवान्, महाराजं भोजं दृष्टवान्। एवमभवत्, कश्चन पुरुषः आगतवान् अस्ति, तस्य विद्वत्स्वरूपम् एतादृशमस्ति,
पण्डितस्वरूपं तस्य कीदृशमस्ति पाण्डित्यस्वरूपम् इति चेत् विद्वत्स्वरूपम् एतादृशमस्ति अस्माभिः एवमुक्तं सः एवं व्याख्यानं कृतवान् इति सर्वमपि निवेदयामास राजा च स्वमभिप्रायं साक्षात् विदितवन्तं तं महेशमिव महापुरुषं मन्यमानः सभाम् अभ्यगात् महाराजस्तु स्वकीयम् अभिप्रायं सः साक्षात् ज्ञातवान् साक्षात् विदितवान् ज्ञातवान् साक्षात् विदितवन्तं तं महेशमिव महापुरुषं मन्यमानः कीदृशः महापुरुषः अस्ति महेशः इव महापुरुषः अस्ति महेशमिव महापुरुषं मन्यमानः चिन्तयन् सः सभाम् अगात् महाराजः अपि सभाम् आगतवान् स च स्वस्ति इत्याह राजानं सः महाराजं दृष्ट्वा किमुक्तवान् स्वस्ति इति वदति राजा च तम् आलिङ्ग्य प्रणम्य निजकरकमलेन तत्करकमलम् अवलम्ब्य सौधान्तरं गत्वा प्रोत्तुङ्गगवाक्षे उपविष्टः प्राह महाराजः किं कृतवान् प्रथमं तस्य आलिङ्गनं कृतवान् अनन्तरं प्रणामं कृतवान् आलिङ्ग्य प्रणम्य निजकरकमलेन स्वस्य करकमलेन तस्य करकमलम् अवलम्ब्य तस्य करकमलं गृहीत्वा सौधान्तरं गत्वा नाम स्वगृहं पार्श्वे अस्ति किल सौधान्तरं गत्वा प्रोत्तुङ्गगवाक्षे उपविष्टः उपरि गतवान् उपरि गवाक्षः अस्ति उन्नतस्थाने प्रोत्तुङ्गगवाक्षः अस्ति गवाक्षः वातायनं प्रोत्तुङ्गगवाक्षे उपविष्टः प्राह सौधशब्दस्य भवनं यदस्ति तस्य सौधम् इति उच्यते किमर्थम् इति चेत् सर्वेषु भवनेषु सामान्यतः सुधायाः लेपनं क्रियते पेण्ट् सुधालेपनं क्रियते सुधया लिप्तं सौधम् इति भवनम् इत्यर्थे सौधम् इति शब्दस्य प्रयोगः क्रियते सुधया लिप्तं सौधम् इति पार्श्वे तस्य सौधमस्ति सौधं नीतवान् गवाक्षसमीपे उपविश्य सः अनन्तरं प्राह वितर्किका न सौधं भवनमेव तत्र गवाक्षसमीपे वातायनसमीपं गत्वा गवाक्षं गत्वा सः तदनन्तरं पृष्टवान् वयं चेत् सामान्यतः किं कुर्मः भवतः नाम किम् इति पृच्छामः किल सः इदानीं पृच्छति विप्रा भवन्नाम्ना का गवाक्ष उपविष्टः सन्धिः अस्ति तत्र गवाक्षे उपविष्टः अस्य गवाक्षै उपविष्टः ऐ आदेशः भवति यकारस्य लोपः भवति भगवद्गीतायां त इमेव स्थिताः इत्यादि रूपमस्ति किल ते इमे आम् आं सत्यं किं भगिनि प्र उत्तुङ्ग उन्नतं प्र इति उपसर्ग प्रोन्नतं प्रोत्तुङ्गम् अति उन्नतम् इत्यर्थः प्रोन्नतगवाक्षे उपविष्टः उन्नते गवाक्षे नाम गवाक्षस्य समीपे इत्यर्थः तत्र उपविष्टः सः प्राह विप्रा भवन्नाम्ना कानि अक्षराणि सौभाग्यावलम्बितानि भवतः नाम्नि कानि अक्षराणि सन्ति तानि अक्षराणि सौभाग्यम् अवलम्बन्ते तेषाम् अक्षराणां भाग्यं तत् न वा कालिदास ककारः आकारः लकारः इकारः एते सर्वैकिन्त एतेषां सर्वेषां वर्णानां भाग्यं तत् अतः भवतः नाम भवितुं नाम कानि अक्षराणि भवतः नाम्ना सौभाग्यम् अवलम्बन्ते भवन्नाम्ना सौभाग्यावलम्बितानि अक्षराणि कानि सरलभाषया वक्तव्यं चेत् भवतः नाम किम् इति वक्तव्यं भवतः नामत्वं प्राप्य कानि अक्षराणि सौभाग्यं प्राप्तवन्ति सन्ति इति तात्पर्यं द्वितीयं कस्य वा देशस्य भवद्विरहः सुजनान् बाधते कुतः आगतवान् इति वक्तुं शक्यते वदन्नस्ति भवान् यस्मिन् देशे अस्ति तस्मिन् देशे जनाः सर्वेपि आनन्देन तिष्ठन्ति तस्मात् देशात् भवान् आगच्छति चेत् जनाः सर्वे विरहवेदनया पीडिताः भवन्ति
अतः कस्मात् देशात् तद् लिखति कस्य देशस्य भवद्विरहः सुजनान् बाधते कस्य देशस्य जनान् भवतः विरहः इदानीं बाधते भवान् कुतः आगतवान् इति तात्पर्यं वयं चेत् भवतः नाम किं कुतः आगतवान् इति पृच्छामः एषः कविः खलु अतः एवं पृच्छन्नस्ति अतः एव कविः अस्ति सः भवन्नाम्ना कानि अक्षराणि सौभाग्यावलम्बितानि सन्ति अनन्तरं कस्य वा देशस्य सुजनान् भवद्विरहः बाधते इति पृष्टवान् ततः कविः लिखति राज्ञः हस्ते स न वदति पूर्वमपि सः शङ्करकविः अपि शङ्करः इति लिखित्वा दर्शितवान् सः भूमौ लिखति एषः किञ्चित् आत्मीयता अधिका अस्ति इति महाराजस्य हस्तमेव आकृष्य तस्य हस्ते एवं लिखति स इदानीं कदाचित् नाम न वक्तव्यम् इति किमपि स्यात् न जानामि न स्यात् सा किमर्थं लिखति न वदति इति पृच्छति स्यात् कदाचित् न जानामि अतः इदानीम् एषः किं करोति इति चेत् ततो कविः लिखति राज्ञः हस्ते कालिदासः इति न काल्याः दासः कालीदासः इति शब्दः भवति वस्तुतः प्रसङ्गवशात् वदामि इदानीं कश्चन जनः कालीमातरं पूजयति अस्ति चेत् सः काल्याः दासः कालीदासः देव्याः स्तोत्रं देवीस्तोत्रम् इत्येव देवीस्तोत्रम् इति न भवति एमे काल्याः दासः कालीदासः किन्तु अनन्तरकाले तत् एषः कविः यः अस्ति तस्मिन् अर्थे रूढम् अभवत् कालिदासः इति अतः कालिदासः इति वदामश्चेत् रघुवंशस्य कर्ता एव अन्यः जनः काल्याः दासः अस्ति चेत् सः कालिदासः एव संज्ञा इति कृत्वा विश्वामित्र इत्येकः शब्दः अस्ति ऋषि इदानीम् अन्यः जनः अस्ति सः विश्वस्य एव मित्रं चेत् सः जनः विश्वमित्रः अथवा सः विश्वमित्रः किन्तु विश्वामित्रः इति वदामश्चेत् सः एव ऋषिः यः रामलक्ष्मणयोः गुरुः अस्ति संज्ञायाम् इति किमपि सूत्रमस्ति अतः विश्वामित्रः नाम सः एव कालिदासः नाम रघुवंशकुमारसम्भवयोः कर्ता सः एव कालिदासः अन्यः अस्ति चेत् कालिदासः भवति एषः कालिदासः एव मा भवतु इति सः कालिदासः इति राजा वाचयित्वा पादयोः पतति तावता एव राजा कालिदासस्य कीर्तिं श्रुतवान् आसीत् इति मन्ये अतः इदानीं तानि अक्षराणि वाचयित्वा तस्य पादयोः पतति ततः तत्र आसीनयोः कालिदासभोजराजयोः आसीत् सन्ध्या गवाक्षस्य समीपे उपविष्टवन्तः किल तदा एव तत्र उपविष्टयोरेव तयोः तावति काले सन्ध्यासमयः जातः सन्ध्या जाता राजा सखे सन्ध्यां वर्णय इति अवादीत् अन्यत् किं कार्यं सन्ध्याकालः जातः दृष्टवान् राजा उक्तवान् सन्ध्यां वर्णय सखे सन्ध्यां वर्णय इति अवादीत् कालिदासः प्राह कालिदासः वदति व्यसनिन इव विद्या क्षीयते पङ्कजश्रीः मुनिन इव विदेशे दैन्यमायान्ति भृङ्गाः नृपतिरिव लोकं पीडयत्यन्धकारो गन्धनमिव कृपणस्य व्यर्थतामेति चक्षुः सन्ध्यायाः वर्णनं पश्यन्तु कथं वर्णयन् अस्ति इति चेत् व्यसनिनः विद्या इव पङ्कजश्रीः क्षीयते सूर्यः यदा प्रकाशमानः भवति कमलम् अत्यन्तं शोभमानं भवति सूर्यस्य अस्तगमनं भवति चेत् तदा पङ्कजश्रीः क्षीयते क्षीणा भवति न्यूना भवति कथमिव इति चेत् व्यसनिनः विद्या इव कश्चन दुर्व्यसनशीलः अस्ति चेत् तस्य विद्या किं भवति गच्छता कालेन क्षीणा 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 भवति
अतः व्यसनिनः विद्या यथा क्षीणा भवति तथैव इदानीं सन्ध्याकाले कमलानां पंकजानां कान्तिः अस्ति सा क्षीणा भवति। पंकजश्रीः क्षीयते, वर्धते क्षीयते चैव इत्यस्ति किल, क्षीयते। गुणिनः इव विदेशे दैन्यमायान्ति भृङ्गाः। गुणिनः सन्ति चेदपि विदेशं गच्छन्ति चेत् तत्र केषामपि परिचयः नास्ति। अतः गुणिनः विदेशं गच्छन्ति चेत् तत्र दैन्यम् आयान्ति, दीनतां प्राप्नुवन्ति। वयम् इदानीं बहु जानीमः इति चिन्तयामः, किन्तु अन्यदेशं गच्छामि चेत्, देशं किं नगरान्तरं गच्छामि चेत्, मुम्बै नगरं माम् एकमेव प्रेषयन्ति चेत् मया रैल्वे स्टेशन् कथं गन्तव्यमिति मया न ज्ञायते एव, अहं दैन्यं प्राप्नोमि। एवं विदेशं गताः चेत् गुणिनः अपि विदेशं गताः दैन्यं प्राप्नुवन्ति। यथा विदेशे गुणिनः दैन्यं प्राप्नुवन्ति तथा एते भृङ्गाः इदानीं दैन्यं प्राप्नुवन्ति। भृङ्गाः कमलेषु विद्यमानं मकरन्दं पिबन्ति। सन्ध्याकाले कमलानां मुखमेव म्लानं यदा भवति, मुकुलितं भवति, तदा एतद् किं मकरन्दं न प्राप्नुवन्ति। अतः ते इदानीं भृङ्गाः दैन्यं प्राप्नुवन्ति। अतः विदेशे गुणिनः इव भृङ्गाः दैन्यम् आयान्ति। कुनृपतिः इव लोकं पीडयति अन्धकारः। इदानीं सन्ध्यासमये अन्धकारः सन्निहितः, अन्धकारः सम्पूर्णं लोकमेव पीडयति। कथमिव इति चेत् कुनृपतिः इव, दुष्टः राजा इव। कुत्सितः राजा अस्ति चेत् सः किं करोति, विविधप्रकारैः लोकान् पीडयति। एवमेव अन्धकारः अपि इदानीं लोकान् पीडयति। धनमिव कृपणस्य व्यर्थतामेति चक्षुः। अन्धकारे जाते सति चक्षुः अस्ति चेदपि द्रष्टुं न शक्नोमि, अतः चक्षुः व्यर्थमेव। कथमिव इति चेत् कृपणस्य धनमिव। कृपणस्य धनं यथा व्यर्थं भवति तथैव इदानीम् अन्धकारे जाते सति अस्माकं चक्षुः अपि व्यर्थं भवति। अतः कृपणस्य धनमिव चक्षुः अपि व्यर्थताम् एति प्राप्नोति इत्यर्थः। नेत्रमपि व्यर्थतां प्राप्नोति इदानीं। सो एवं चतुरः विषयान् सः वर्णितवान् अस्ति एकस्मिन् श्लोके। ततः क्रमेण भोजकालिदासयोः प्रीतिरजायत। तदनन्तरं भोजराजस्य कालिदासस्य च महती प्रीतिः जाता। प्रतिदिनं प्रायशः वातायनस्य पार्श्वे उपवेशनं वर्णनमेव, महान् सन्तोषः जातः। व्यसनिनः विद्या यथा क्षीयते। व्यसनिनः दुर्व्यसनशीलस्य विद्या यथा क्षीणा भवति तद्वत् पंकजश्रीः, कमलस्य श्रीः, कमलस्य लक्ष्मीः, कान्तिः या अस्ति सापि क्षीयते। एवमेव विदेशे गुणिनः यथा दैन्यम् आयान्ति। गुणिनः इति प्रथमाविभक्ति बहुवचनं। विदेशे यथा गुणिनः दैन्यम् आयान्ति तथा भृङ्गाः अपि इदानीं दैन्यम् आयान्ति। कुनृपतिः यथा लोकं पीडयति तद्वत् अन्धकारः अपि इदानीं लोकं पीडयति। कृपणस्य धनं यथा व्यर्थतामेति तद्वत् चक्षुः अपि इदानीं व्यर्थतां प्राप्नोति। नेत्रमस्ति चेदपि द्रष्टुं न शक्नोति, अतः चक्षुः व्यर्थतां प्राप्नोति। तद्वत् अनन्तरं ततः क्रमेण भोजकालिदासयोः प्रीतिः अजायत। वेगेन कुर्मः, किञ्चित् कुर्मः वा, अथवा दशनिमेषः भोजनविषये एव अस्ति, अतः भोजनं वदामि। ततः कदाचित् श्रुतिस्मृतिपारङ्गताः केचित् राजानं कवित्वप्रियं ज्ञात्वा क्वचिन्नगरात् बहिः भुवनेश्वरी प्रसादेन कवित्वं करिष्यामः इति उपविष्टाः। तावता लोके सर्वत्र वार्ता प्रसारिता अभवत्। भोजराजः अत्यन्तं कवित्वप्रियः अस्ति,
कालिदासं तु अत्यन्तं सः इच्छति प्रीणाति अन्येषां कवीनामपि गौरवं ददाति कविभ्यः बहु बहु ददाति कियत् ददाति इत्युक्ते उक्तवान् किल अक्षरलक्षं ददाति इति तथा प्रसिद्धिः आसीत् कदाचित् केचन श्रुतिपारगाः वैदिकाः केचन वेदं जानन्ति तादृशाः श्रुतिस्मृतिपारगाः वैदिकाः केचन छान्दसाः इत्यपि शब्दः अस्ति राजानं कवित्वप्रियं ज्ञात्वा महाराजः कवित्वप्रियः अस्ति इति ज्ञात्वा क्वचित् कदाचित् क्वचित् नाम कुत्रचित् नगरात् बहिः भुवनेश्वरी प्रसादेन भुवनेश्वरी मन्दिरमस्ति भुवनेश्वरी मन्दिरं पूर्वमागतमासीत् कथा भुवनेश्वरी मन्दिरं गत्वा तस्याः देव्याः प्रसादेन भुवनेश्वरी प्रसादेन वयमपि कवित्वं करिष्यामः कवेः कार्यं कवित्वं वयमपि कवित्वं करिष्यामः इति निश्चयित्वा निश्चयं कृत्वा उपविष्टाः गत्वा उपविष्टवन्तः सर्वेपि तेषु एकेन पण्डितं मन्येन एकः चरणः अपाठी पञ्चषड् जनाः गत्वा उपविष्टवन्तः कवित्वं कुर्मः इति तन्मध्ये एकः बहु प्रयत्नेन सः कः इति चेत् पण्डितं मन्यः विशिष्टः शब्दः पण्डितं मन्यः नाम आत्मानं पण्डितं मन्यते इति पण्डितं मन्यः पण्डितवत् आचरति आत्मानं पण्डितं मन्यते पण्डितं मन्यः एषः एकः कीदृशः अस्ति पण्डितं मन्यः अस्ति तादृशेन पण्डितं मन्येन एकः चरणः अपाठि श्लोकस्य एकः चरणः तेन पठितम् अपाठि कर्मणि लकारः इत्युक्तवान् किल तेन कर्मणि लिट् लकार तेन श्लोकस्य एकः चरणः अपाठि श्लोके चत्वारः चरणाः भवन्ति यथा इदानीं पश्यन्तु व्यसनिनैव विद्या क्षीयते पङ्कजश्रीः इति एकः चरणः एवं चत्वारः चरणाः सन्ति तेन एकः श्लोकः एकस्य श्लोकस्य एकः चरणः पठितः किमिति वयं महाराजस्य समीपं गच्छामः गत्वा किं प्रार्थयामहे इति चेत् किम् आवश्यकम् अस्माकं भोजनम् आवश्यकम् अतः एकः चरणः पठितः भोजनं देहि राजेन्द्र अनुष्टुप् श्लोकः अस्ति चेत् एकस्मिन् चरणे 8 अक्षराणि भवन्ति अतः इदानीम् 8 अक्षराणि किमिति भोजनं देहि राजेन्द्र इति तत्र नास्ति श्लोके अन्तर्गच्छति न अन्तर्गच्छति अतः एकः चरणः पठितः किमिति भोजनं देहि राजेन्द्र इति अन्येन अपाठि तद् श्रुत्वा अन्यस्य स्फूर्तिः आगता तावद् योजयितुं शक्नोति भोजनं देहि इत्युक्तं किल कीदृशं भोजनं किं किम् आवश्यकम् इति चेत् भोजने घृतसूपसमन्वितं तत्र घृतमपि आवश्यकम् अनन्तरं सूपः अपि आवश्यकः दाळितोवे इति वदन्ति वा सूपः अपि आवश्यकः एव घृतसूपसमन्वितं घृतेन सूपेन च युक्तं भोजनं देहि राजेन्द्र भोजनस्य विशेषणं कीदृशं भोजनम् इति चेत् घृतसूपसमन्वितं भोजनं देहि अतः श्लोकस्य अर्धभागः समापितः भवति भोजनं देहि राजेन्द्र घृतसूपसमन्वितम् इत्यभवत् उत्तरार्धं न स्फुरितं पूर्वार्धं तु रचितम् अभवत् किन्तु उत्तरार्धं न स्फुरितमेव ततो देवताभवनं कालिदासः प्रणामार्थमगात् सौभाग्यवशात् तस्मिन्नेव समये कालिदासः देव्याः प्रणामं कर्तुं तदेव मन्दिरम् आगतवान् तस्मिन्नेव समये देवताभवनं मन्दिरं कालिदासः प्रणामार्थम् आगतवान् तं वीक्ष्य द्विजाः ऊचुः एते ब्राह्मणाः कस्य समीपं गत्वा उक्तवन्तः अस्माकं समग्रवेदविदामपि भोजः किमपि नार्पयति वयं कीदृशः इति चेत् समग्रवेदविदः सम्पूर्णं वेदं जानीमः समग्रमपि वेदं जानीमः वेदविदः स्मः समग्रवेदविदां वेदज्ञानामपि अस्माकं भोजः किमपि न अर्पयति भवादृशां हि यथेष्टं दत्ते भवादृशाः कवयः ये सन्ति तेभ्यः सर्वेभ्यः स यथेष्टं दत्ते ददाति एव दत्ते
उभयपदी अस्ति ददाति दादातुः आत्मनेपदी चेत् दत्ते इति रूपं भवति। ततः अस्माभिः कवित्वविधानधिया अत्र आगतम्। अतः वयं सर्वेपि कवित्वविधानधिया कवित्वं करणीयम् इति बुद्ध्या धीः बुद्धिः कवित्वविधानं कवित्वकरणं कवित्वविधानधिया अस्माभिः अत्र आगतम्। कवित्वं किञ्चित् करणीयमिति कृत्वा वयं सर्वे अत्र आगताः स्मः। चिरं विचार्य पूर्वार्धम् अभ्यधायि चिरं विचार्य बहुकालपर्यन्तं विचारं कृत्वा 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 अस्माभिः पूर्वार्धम् अभ्यधायि उक्तं। पूर्वार्धम् अस्माभिः उक्तं। ते पुरातनकाले सर्वस्यापि लेखनमेव आवश्यकमिति नासीत्। वदति चेत् तदेव श्रुतिः श्रवणं नाम श्रवणेन स्मरणं भवति। पूर्वार्धम् अस्माभिः अभ्यधायि उत्तरार्धं कृत्वा देहि। उत्तरार्धं तु न स्फुरति एव, अतः उत्तरार्धं भवान् कृत्वा ददातु। ततः अस्मभ्यं किमपि प्रयच्छति। भवान् उत्तरार्धं कृत्वा ददाति चेत् वयं द्वयमपि योजयित्वा महाराजस्य समीपं गत्वा श्रावयामः। ततः सः अस्मभ्यं किमपि प्रयच्छति ददाति इत्युक्त्वा तत्पुरस्तात् अर्धम् अभाणि। श्लोकस्य अर्धभागः उक्तः, अभाणि उक्तः। तदपि लिट्लकारः कर्मणि श्लोकार्धम् अभाणि। अभ्यधायि अपि अभि अधायि अभ्यधायि अनन्तरं तत्पुरस्तात् अर्धम् अभाणि। स च तत् श्रुत्वा कालिदासः तद् श्रुतवान्। श्रुत्वा सः पुनः अर्धं योजितवान्। माहिषञ्च शरच्चन्द्र चन्द्रिकाधवलं दधी इति सः योजितवान्। सः किं योजितवान् इति चेत् भोजनं देहि राजेन्द्र। कीदृशं भोजनं? घृतसूपसमन्वितं, घृतेन सूपेन समन्वितं भोजनं भवेत्। किन्तु कालिदास अन्यम् एकम् अंशं योजितवान्। कीदृशम् इति चेत् दधि अपि ददातु। कीदृशं दधि इति चेत् सः वदति माहिषं दधि, महिषी सम्बद्धं दधि। धेन्वाः दधिना माहिषं दधि चेत् अत्यन्तं किं भवति? पिच्छिलं घनं भवति माहिषं दधि चेत्। गोः अथवा धेन्वाः दधि चेत् किञ्चित् जलमयं भवति। अतः माहिषं दधि भवेत्। पुनः तद् कीदृशं भवेत् इति चेत् शरच्चन्द्रचन्द्रिकाधवलम्। शरत्कालस्य यः चन्द्रः अस्ति शरच्चन्द्रः, शरच्चन्द्रस्य या चन्द्रिका अस्ति, कौमुदी अस्ति, शरच्चन्द्रचन्द्रिका अस्ति, तद्वत् धवलं भवेत्। कीदृशं धवलम् इति चेत् सामान्यं धवलं न, शरच्चन्द्रचन्द्रिकावत् धवलं शुभ्रं श्वेतं तादृशं दधि ददातु। अतः शरच्चन्द्रचन्द्रिकाधवलं दधि, तादृशदधिसहितम् अनन्तरं घृतं सूपं तत्समन्वितं भोजनं देहि ददातु। भोजनं देहि तेन सह दधि अपि देहि। दधि कीदृशम् इति चेत् शरच्चन्द्रचन्द्रिकाधवलं दधि देहि। स योजितवान् इति आह। ते च राजभवनं गत्वा दौवारिकानूचुः। राजभवनं गतवन्तः। तत्र ये दौवारिकाः द्वारे ये तिष्ठन्ति, द्वाररक्षकाः द्वारपालाः, दौवारिकान् ऊचुः गत्वा उक्तवन्तः। किमिति? वयं कवितां कृत्वा समागताः। वयं कवितां कृतवन्तः, कवितां रचितवन्तः, कवितां कृत्वा समागताः। राजानं दर्शयत, महाराजस्य दर्शनं कारयतु इति उक्तवन्तः। ते च कौतुकात् हसन्तः गत्वा राजानं प्रणम्य प्राहुः। ते अत्यन्तं विस्मयम् अनुभूतवन्तः। किमर्थं? प्रतिदिनं मन्त्रं पठितुम् आगच्छन्ति एते पुरोहितसदृशाः सन्ति, वैदिकाः सन्ति, अद्य कवितां कृत्वा आगताः इति वदन्ति। अतः ते विस्मिताः भूत्वा कौतुकात् हसन्तः, कौतुकाद्धसन्तः गत्वा राजानं प्रणम्य प्राहुः उक्तवन्तः। पंडिताः केचन आगताः सन्ति। राजमाशनिभैर्दन्तैः कटिविन्यस्तपाणयः द्वारि तिष्ठन्ति राजेन्द्र
ಛಾಂದಸಾ ಶ್ಲೋಕಶತ್ರವಃ ते दौवारिकाः अपि पण्डिताः सन्ति सम्यक् जानन्ति अतः ते वदन्ति केचन आगताः सन्ति ते कथं सन्ति इति चेत् कटिविन्यस्तपाणयः सन्ति कटिमध्ये हस्तं संस्थाप्य स्थिताः सन्ति कटिविन्यस्तपाणयः सन्ति तादृशाः पुनः कीदृशाः सन्ति इति चेत् राजमाशनिभाः दन्ताः तेषां दन्ताः कथं सन्ति इति चेत् माषं दृष्टवन्तो वा माषधान्यं किञ्चित् कृष्णवर्णं भवति महाराजमाष तत्रापि बृहत् माष राजमाषनिभाः दन्ताः सर्वेषां प्रायशः ताम्बूलचर्वणं कृत्वा दन्ताः सर्वेपि कृष्णतां गताः सन्ति राजमाषनिभाः दन्ताः सन्ति तादृशैः राजमाषनिभैः दन्तैः उपलक्षणा इति वदन्ति तादृशदन्तैः सहिताः केचन छान्दसाः द्वारि तिष्ठन्ति कुत्र तिष्ठन्ति द्वारे तिष्ठन्ति ते वस्तुतः छान्दसाः नाम वैदिकाः वेदमन्त्रान् कथयन्ति छान्दसाः तिष्ठन्ति ते वस्तुतः श्लोकशत्रवः श्लोकान् न जानन्ति वस्तुतः श्लोकानां शत्रवः एव छान्दसाः श्लोकशत्रवः द्वारि तिष्ठन्ति द्वारे तिष्ठन्ति किं कुर्मः अन्तः प्रवेशयामो वा मास्तु वा इति महाराजं पृच्छन्तः सन्ति अतः राजमाशनिभैः दन्तैः तत्र किम् उपलक्षणा इति वदन्ति किमस्ति व्याकरणसूत्रे एकमस्ति किमस्ति जटाभिः तापसः इति एकम् उदाहरणमस्ति जटाभिः उपलक्ष्यमाणः एवमेव राजमाशनिभैः दन्तैः उपलक्ष्यमाणाः तैः सूच्यमानाः इत्यर्थः तादृशाः पण्डिताः स्थिताः सन्ति तेषाम् इदानीं प्रवेशं दद्मो वा इति पृच्छति राज्ञा प्रवेशिताः ते राजा प्रवेशयतु इत्युक्तवान् ते सर्वे प्रवेशिताः भवन्ति राज्ञा प्रवेशिताः ते दृष्टराजसंसदः मिलिताः सन्तः राजसंसत् आसीत् तान् सर्वान् अपि दृष्टवन्तः ते दृष्टराजसंसदः ते मिलिताः सन्तः सर्वेपि सम्मिलिताः सन्तः सहैव कवित्वं पठन्ति स्म सर्वेपि 7 वा 8 जनाः आसन् सर्वेपि मिलित्वा मम एव श्लोकः एषः इति कृत्वा सर्वे मिलित्वा पठितवन्तः किमिति चेत् भोजनं देहि राजेन्द्र घृतसूपसमन्वितं माहिषञ्च शरच्चन्द्र चन्द्रिकाधवलं दधीति राजा तच्छ्रुत्वा उत्तरार्धं कालिदासेन कृतमिति ज्ञात्वा विप्राणाः श्रुतवान् सः उत्तरार्धं श्रुत्वा एतदेतैः रचितं न निश्चयेन केन रचितं स्यात् कालिदासेन रचितं स्यात् इति ज्ञात्वा विप्रान् आह येन पूर्वार्धं कारितं तन्मुखात् कवित्वं कदाचिदपि न करणीयम् पूर्वार्धं येन रचितमस्ति भोजनं देहि राजेन्द्र घृतसूपसमन्वितम् इति रचितमस्ति येन कृतमस्ति तेन कवित्वं कदाचिदपि न करणीयं पुनः कदापि तेन कवितायाः रचना न करणीया उत्तरार्धस्य किञ्चित् दीयते अतः मया किञ्चित् पारितोषिकं दातव्यम् उत्तरार्धस्य कृते किञ्चित् दीयते न पूर्वार्धस्य कृते तु किञ्चिदपि न दीयते इत्युक्त्वा प्रत्यक्षरलक्षं ददौ माहीशञ्च शरच्चन्द्रचन्द्रिकाधवलं दधि नाम कति अक्षराणि सन्ति 16 अक्षराणि सन्ति अतः 16 नाणकानि सह ददौ इत्युक्त्वा प्रत्यक्षरलक्षं ददौ दत्तवान् एवं प्रसिद्धः एकः श्लोकः अस्ति एकवारं सर्वे वदामः भोजनं देहि राजेन्द्र घृतसूपसमन्वितं माहिषञ्च शरच्चन्द्र चन्द्रिकाधवलं दधि इदानीं भोजनं देहि योगीन्द्र इति वा यद्वक्तव्यं तद्वदन्तु भोजनं देहि इति उक्त्वा गच्छामः भोजनं स्वीकर्तुं पूर्वार्धस्य कृते किमपि न दत्तवान् सरलमस्ति उत्तरार्धमस्ति श्लोकस्य उत्तरार्धस्य कृते प्रत्यक्षरलक्षं प्रत्येकमक्षरस्य एकलक्षं
तत्र तदस्ति दधि अस्ति किल दध्नः विशेषणमस्ति किल तद्विशेषणं कियत् सुन्दरमस्ति चन्द्रिका शरच्चन्द्रचन्द्रिका धवलं दधि अस्ति किल उपमा कालिदासस्य तादृशमस्ति दधि शरत्कालस्य चन्द्रस्य या चन्द्रिका भवति तद्वत् शुभ्रं दधि तत्र सौन्दर्यमस्ति शरच्चन्द्रचन्द्रिकाधवलं दधि अस्ति किल तत्र वैशिष्ट्यमस्ति तदर्थं प्रत्यक्षरं दत्तं पूर्वार्धे किमस्ति भोजनं ददातु महाराज भोजनं देहि राजेन्द्र तावदेव किम् आवश्यकं कृतं सूपं तत्र भवेत् कृतसूपसमन्वितम् अत्र किमपि कवित्वं नास्ति अतः अग्रे सौन्दर्यमस्ति तदर्थं प्रत्यक्षरं लक्ष्यं ददौ निभैः सन्निभैः सदृशैः राजमाशसदृशैः दन्तैः